नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमां न्यायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अथ माहेश्वराणि सूत्राणि अ इ उण ऋलक् ए ओङ् ऐ औच् हयवरट् लण् न्यामाङणनं झभन्य घढधष् जबगडदश् खफछठथ चटतव् कपय् शषसर् हल् इति माहेश्वराणि सूत्राणि। लघुसिद्धान्तकौमुद्याः अस्मिन् भागे प्रथमाध्याये अस्माभिः व्याकरणशास्त्रस्य केचन मूलभूताः अंशाः अधीताः सन्ति। तेषां विषये सम्यक् जानीमः चेदेव अग्रे अग्रे अध्ययनं कर्तुं शक्नुमः। तत्र किं किम् अधीतम् इति आदौ पुनरावर्तनं कृत्वा अग्रे गच्छामः। आदौ केषुचित् वर्गेषु गतिः यद्यपि मन्दा स्यात् तथापि बहवः अत्र प्रथमवारं पाणिनीयम् अधीयते इत्यतः सम्यक् ज्ञात्वा एव अग्रे गच्छामः इति। तत्र लघुसिद्धान्तकौमुद्याम् आदौ संज्ञाप्रकरणम् अस्ति प्रथमं। तत्र आदौ माहेश्वरसूत्राणि दीयन्ते। ततः इति माहेश्वराणि सूत्राणि अणादिसंज्ञार्थानि। एवं 14 माहेश्वरसूत्राणि उक्तानि। किमर्थम् अयं विशिष्टः क्रमः आद्रियते इति प्रश्नः। यतोहि सामान्यतः यदा वर्णानाम् अध्ययनं क्रियते अ आ इ ई एवं क ख ग घ ङ तत्र भिन्नः क्रमः दृश्यते। अत्र माहेश्वरसूत्रेषु ते एव वर्णाः किन्तु भिन्नक्रमेण उपदिष्टाः सन्ति। किमर्थम् इति चेत् इति माहेश्वराणि सूत्राणि अणादिसंज्ञार्थानि। अण् इत्यादि प्रत्याहाराः अग्रे उच्यन्ते। संज्ञाः अण् इति संज्ञा, अच् इति संज्ञा, हल् इति संज्ञा। तदर्थं तदेव प्रयोजनम्। अण् अक् इत्यादि प्रत्याहारनिर्माणम् एव प्रयोजनं भवति माहेश्वरसूत्राणां। तदर्थमेव इमानि कृतानि सन्ति। येषाम् अन्त्याः इतः। येषां 14 संख्याकानां माहेश्वरसूत्राणाम् अन्त्याः अन्तिमवर्णाः। प्रतिसूत्रम् अन्ते यः वर्णः दृश्यते। अ इ उण् इत्यत्र नकारः, ऋलक् इत्यत्र ककारः, ए ओङ् इत्यत्र ङकारः। ते अन्त्याः इतः इतः इत् इति संज्ञां प्राप्नुवन्ति। हकारादिषु अकारः उच्चारणार्थः। ह य व र इत्यत्र सर्वत्र केवलस्य व्यञ्जनस्य उच्चारणं नास्ति। ह य व ऋ इति अकारसहिततया ह य व इत्यादि पठ्यन्ते। तत्र अकारः उच्चारणार्थः। उच्चारणसौलभ्यं कल्पयितुम् अकारः तत्र निर्दिष्टः अस्ति। किन्तु अकारस्य स्थानम् अ इ उण् इत्यत्र एव। हयवरट् इत्यत्र अकारः नास्ति, न परिगण्यते। न्यामङणनम् इत्यादिषु अपि अकारः न परिगण्यते इत्यर्थः। सर्वोऽपि अकारः झभञ् घढधष् जबगडदश् सर्वत्र
यः अकारः श्रूयते सः उच्चारणार्थः। लण् मध्ये तु इत् संज्ञकः। लण् इति षष्ठं माहेश्वरसूत्रं यदस्ति तत्र एकः अकारः अस्ति, लकारोत्तरः अकारः। सः विशिष्टः, सः केवलम् उच्चारणार्थः नास्ति, तस्य इत् संज्ञा अस्ति। सर्वेषु माहेश्वरसूत्रेषु अन्त्यानां व्यञ्जनवर्णानाम् इत्संज्ञा अस्ति। लण् मध्ये केवलं यः अकारः तस्यापि इत्संज्ञा अस्ति इति पीठिकारूपेण अत्र लघुकौमुदीकारेण उक्तमस्ति। अत्र इत् नाम किम्, अण्णादिसंज्ञाः काः, लण् मध्ये किमर्थम् इत्संज्ञकः इत्यादि प्रश्नानाम् उत्तरम् अग्रे सः एव दास्यति। तत्र प्रथमः प्रश्नः भवति इत् इत्युक्ते किम् इति। तस्य उत्तरमस्ति हलन्त्यम् इति सूत्रम्। उपदेशे अन्त्यं हल् इत् स्यात् इति सूत्रार्थः। उपदेशः आद्योच्चारणम्। प्रथमवारं यदा पाणिनिना किमपि उपदिश्यते तत् उपदेशः इत्युच्यते। सामान्यतः स्वीकुर्मः चेत् सूत्रं, धातुः, गणः, आगमः, प्रत्ययः, आदेशाः, एते सर्वेपि उपदेशाः भवन्ति। तेषु अन्ते विद्यमानस्य व्यञ्जनवर्णस्य इत् इति संज्ञा हलन्त्यम् इति सूत्रेण दीयते। हलन्त्यम् इति संज्ञासूत्रम्। अत्र का संज्ञा उच्यते? इत् इति संज्ञा उच्यते। कस्य इत् संज्ञा भवति? उपदेशे अन्ते विद्यमानस्य हलः व्यञ्जनवर्णस्य इत् संज्ञा भवति इति ज्ञातम्। सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र इति अग्रिमं वाक्यम्। अनुवृत्तिः इति व्याकरणे बहु मुख्यः अंशः। एकं सूत्रम् अवगन्तुं सूत्रे कानि कानि पदानि सन्ति इति ज्ञातव्यम्। पूर्वसूत्रात् किं किं पदम् अत्र अनुवर्तते इत्यपि ज्ञातव्यम्। तद् ज्ञात्वा सम्पूर्णं सूत्रं भवति। अग्रे सम्पूर्णस्य सूत्रस्य कः अर्थः इति ज्ञातुं शक्नुमः। अतः अत्र उपदेशे इत् इति पदद्वयम् अस्मिन् सूत्रे अनुवर्तते। कस्मिन् सूत्रे केषां पदानाम् अनुवृत्तिः भवति इति व्याख्यानादिकम् अथवा वृत्तिग्रन्थं दृष्ट्वा वयं जानीमः। द्वितीयं सूत्रमस्ति अदर्शनं लोपः इति। इदमपि संज्ञासूत्रमासीत्। प्रसक्तस्य अदर्शनं लोपसंज्ञं स्यात्। यः पूर्वं तत्र दृष्टः अथवा श्रुतः तस्य उच्चारणप्रसङ्गः विद्यते, तस्य अदर्शनं, सः न दृश्यते चेत् तस्य लोपः इति संज्ञा भवति। अदर्शनं लोपः इति संज्ञासूत्रम्। तत्र कः लोपसंज्ञः भवति? अदर्शनम् एव लोपसंज्ञं भवति। तृतीयं सूत्रमासीत् तस्य लोपः इति। तस्य इतः लोपः स्यात् इति सूत्रार्थः। इत् इति अनुवर्तते, षष्ठी विभक्त्या विपरिणम्यते। इतः लोपः, यस्य यस्य इत् संज्ञा अस्ति तस्य लोपः भवति इत्यर्थः। एवञ्च माहेश्वरसूत्रेषु अन्ते विद्यमानानां वर्णानां हलन्त्यम् इत्यनेन इत् संज्ञा भवति, तस्य लोपः इत्यनेन लोपः भवति। नादयः अणाद्यर्थाः। तत्र नकारादीनां निमेषनं किमर्थम्? यदि सर्वदा लोपः भवति तर्हि तेषां किं प्रयोजनम् इति चेत् अण् आदि, अण् अक् इत्यादि प्रत्याहारनिर्माणार्थं ते नकारादयः तत्र निवेशिताः। अण् इत्यादि किम् इति अग्रिमसूत्रेण उच्यते। आदिरन्त्येन सहेता। आदिः अन्त्येन सह इता इति चत्वारि पदानि सन्ति। इदमपि संज्ञासूत्रम्। अनेन बहुविधाः संज्ञाः दीयन्ते। So multiple samjnas are defined by this sutra. So all the pratyahara, each pratyahara is a samjna. Okay, and each pratyahara
is a samgya for all letters which fall between and the first letter itself. So antyena ita sahitaha adihi madhyaganam swasya cha samgya syat iti sutrarthah. Yada maheshwara sutreshu अथवा अन्यत्र कश्चित् आदिः अन्त्येन इत् संज्ञकेन सहितः भवति तदा तेन किं गृह्यते सः प्रत्याहारः इत्युच्यते. So this combination of an adi with an ending it letter is called pratyahara. Saha madhyaganam swasya cha samgya syat. So madhye ye varnaha athava shabdaha santi tesham sarvesham grahanam bhavati prathamasya api grahanam bhavati iti sutrarthaha. Yatha an iti a i u varnanam samgya. एतदस्माभिः दृष्टं गतवर्गे. अण् इत्यत्र आदिः अकारः, अन्त्यः इत् णकारः, अन्त्येन इता सहितः आदिः इत्युक्ते अण्. सः मध्यगानाम् इकार उकारयोः स्वस्य अकारस्य च संज्ञा भवति इति अर्थः. अत्र अंशद्वयम् अहं पुनः वक्तुम् इच्छामि. एकः अंशः मया एव अनवधानात् गतवर्गे नोक्तः. यद्यपि स्वस्य च संज्ञा स्याद् इत्यस्य विवरणं मया दत्तं, तत्र स्वस्य इत्यंशः पूर्वतनसूत्रात् अनुवर्तते. स्लैड् मध्ये तदा नासीत्, अतः मयापि तत्र विशिष्य वक्तुं विस्मृतं. तत्र स्वं रूपं शब्दस्य अशब्दसंज्ञा इति सूत्रमस्ति. ततः स्वं रूपम् इति अनुवर्तते अत्र. When we are bringing that swam roopam from 68 to 71, it is converted into shashti vibhakti. So swam roopam iti tatra prathama vibhaktau asti, adhuna shashti vibhaktau bhavati, atayeva swasya cha samgya syat ityarthah labhyate. So the swasya and rupasya are to be added to the anuvritti in adirantena saheta. The meaning was explained along with it, but the anuvritti was not specifically called out last week. So please make the correction in your notes. So swasya rupasya nama adehe api samgya bhavati ityarthah. So in the sutrartha, if you look at the sutrartha, so antyena ita sahitaha adihi is already in this sutra. Adirantena saheta. So swasya cha is coming from anuvritti. Madhyaganam iti katham agacchati iti bahubhihi bahuvaram prishtam. Gatavarge api uttaram dattam. Adhyaharaha. Adhyaharaha means implied. Yada aham adihi iti vadami. So there is a beginning. Antyam iti vadami. There is an end. आदिहि अन्त्यम इत्युक्ते मध्ये किमपि अस्ति इति भवत्येव. Without something in between, we can neither have an adi nor an antya. अतः मध्यगानाम इति आक्षिप्यते इति साक्षात् उच्यते. आक्षिप्यते means the moment I say adi and antya, that there is something in between that adi and antya is obvious. तत् पृथक् वक्तव्यं नास्ति, तस्य अनुवृत्तिः अपि नास्ति. आदिः अन्त्यम् इत्युक्ते मध्ये ये ये सन्ति तेषां ग्रहणं भवत्येव. अतः मध्यगानाम् इति अध्याहारः इत्युक्तम्. एवञ्च आदिरन्त्येन सहेत इति सूत्रेण प्रत्याहाराः क्रियन्ते. तेषां प्रत्याहाराणां विषये अपि ज्ञातम्. सो पाणिनीय व्याकरणे केषां प्रत्याहाराणाम् उपयोगः अस्ति इति वयं ज्ञातवन्तः. तत्र पाणिनिना प्रयुक्ताः प्रत्याहाराः सन्ति. चै इति वार्तिककारेण प्रयुक्तः, न्यम् इति उणादिसूत्रेषु अस्ति,
र इति अपरः प्रत्याहारः अस्ति। एतत् सर्वं मिलित्वा गणयामः चेत् तत्र 44 प्रत्याहाराः सम्भवन्ति इत्येतावत् गतवर्गे अधीतम्। तत्र प्रश्नाः सन्ति चेत् इदानीं किञ्चित् उत्तरं दत्वा अग्रिमं प्रकरणम् आरब्धुम् इच्छामि, because we have finished one section here. प्रथमः लघुखण्डः अत्र समाप्तः, यत्र वयं माहेश्वरसूत्रेषु वर्णानां विशिष्टं क्रमं ज्ञातवन्तः। इत् संज्ञा का भवति, इत्संज्ञकवर्णानां लोपः भवति, प्रत्याहारनिर्माणं कथं भवति इत्यपि ज्ञातवन्तः। अग्रे संज्ञाप्रकरणस्य मुख्यः भागः अस्ति एतेषां वर्णानाम् इतोपि विस्तरेण अध्ययनम्। इदानीम् अ इ उण् इत्यादिभिः वर्णोपदेशः कृतः, किन्तु तत्र वर्णानां प्रभेदाः सन्ति, अपि च वर्णानां विशिष्टाः धर्माः सन्ति। तेषाम् अध्ययनं वयम् अग्रे करिष्यामः। ततः पूर्वं यदि अस्मिन् भागे प्रश्नाः सन्ति तत् प्रष्टुमर्हन्ति if they are absolutely relevant to what has been taught. If they add to the understanding, I will answer them. कृपया अग्रिम स्तरस्य प्रश्नाः इदानीं मास्तु। रप्रत्याहारः कः, तस्य किं विवरणम् इत्यादि प्रश्नानाम् उत्तरम् इदानीं न दास्यामि। प्रत्याहाराणां कण्ठस्थीकरणं कर्तव्यं वा इति एकः प्रश्नः। नास्ति, माहेश्वरसूत्राणि कण्ठे सन्ति चेत् प्रत्याहाराः ज्ञायन्ते एव। तत्र एते एव प्रत्याहाराः सन्ति इति ज्ञात्वा किमपि प्रयोजनं नास्ति। सूत्रे यदा प्रत्याहारः भवति तत्र के वर्णाः गृह्यन्ते इति ज्ञातव्यं। तदर्थं माहेश्वरसूत्राणि ज्ञायन्ते चेत् अलम्। कति प्रत्याहाराः उपयुक्ताः तदेव अस्ति अत्र स्क्रीन् मध्ये ये दृश्यन्ते ते सर्वेपि प्रत्याहाराः उपयुक्ताः सन्ति पाणिनीयव्याकरणे। रप्रत्याहारस्य विषये इदानीं चिन्ता मास्तु इति उक्तं। तत् त्यजन्तु, अग्रे पश्यामः। यदा पश्यामः तदा तस्य विषये ज्ञायते। अण् प्रत्याहारः द्विधा भवति, उभयं समानं न तदेव उक्तम्। एकवारम् अ इ उण् इत्यत्र णकारेण भवति, द्वितीयवारं लण् इत्यत्र णकारेण भवति। सामान्यतः सर्वेषु सूत्रेषु अ इ उ इत्येतेषाम् एव ग्रहणं भवति। केवलम् एकस्मिन् सूत्रे द्वितीयणकारपर्यन्तम् अण् प्रत्याहारः भवति। अत्र
अद्य ये प्रश्नाः पृष्टाः सन्ति तेषां बहूनां प्रश्नानाम् उत्तरं मया दत्तमस्ति। सर्वैः दृष्टं वा न वा इति न जाने। पुनः वदामि, तत्र कोर्स् पेज् मध्ये पश्यन्ति चेत् तत्र क्वेश्चन् अण्ड् आन्सर् कम्पैलेशन् इति एकः दृश्यते, सञ्चिका अस्ति. It is a spreadsheet, Excel sheet of all questions which have been asked in the previous sessions. So I see that many of these questions are a repeat from the previous sessions. So please go to the course page and click on this compiled question answer sheet. You will have to be signed in. So if you look at that Excel sheet, all the questions of previous sessions, including yesterday's exercise discussion session, all of them have been answered. I have tried not to ignore any question, even if they are not directly answerable. So if your question is cannot be answered at this stage, it would say future classes. But for most of them, at least a basic answer has been given. So please refer to it before repeating the questions again. So you can access it from the course page. It will always be there. The session number is there if you want to go to a specific session, or you can just search and look for your questions. So for all questions, especially today, I see that there are many questions which are repeated from last class. I have included the answer to all that already, right? So please go through this, and then if you still have a question, please raise it again. Okay. आदिरन्त्येन सहेता इत्यत्र अन्त्येन इता सह आदिः इत्यस्ति, सूत्रार्थे तु सहितः इत्यस्ति. There is no difference in that. Saha and sahitah are both the same, along with. So the adi along with the antya it. That is what is the meaning of adirantena saheta. There is one very important question to understand. Why are there different letters as it for each sutra? Why not the same letter in all 14 sutras? If you have the same letter, like say you have everything is nakara, if I say an, how do you know which are the letters which are considered? Say ak is different from ach. Ak comes only till a, I, u, r, l. Ach goes till a, I, u, r, l, a, o, I, o. So if we have the same letter, we cannot even differentiate between the groups of letters. The whole purpose of having the different letters is to make sure we can get these many groups of letters.